अथ श्री सूक्तम. हरि ओम. हिरण्यवर्णाव हरिणीव सुवर्णरजतस्रजां चंद्राव हिरण्मयी लक्ष्मी जातवेदो महावह तां महावह जातवेदो लक्ष्मीं मणपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वाव्रतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवी उपवये श्रीर्मादेवी जुषतां कावसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तान् तर्पयन्तीं पद्मे स्थितां पद्मवर्णान् ताम्योपवये श्रियं चन्द्रां प्रभासा यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टां उदारां तां पद्मिनीमिव शरणमहं प्रपद्ये अलक्ष्मीमेनश्च तां त्वावृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठाम् अलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्णुत मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां ताम्योपवये श्रियं मनसः काममाकूति वाच सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्त्रजन्तु सिग्धानि चिक्लितवसमे गृहे निचद्देवीं मातरं श्रियं वासय मे कुले आर्द्रायकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मणपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यशुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चञ्च श्रीकामः सततं जपेत् पद्मानने पद्मऊरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामांश देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्व पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायु धनौ सूर्यो धनं वसुः धन इन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेय सोमं पिब सोमं पिबतु वृत्रः
सोमन्दनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविदात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं बहुसौख्यलाभं शतसंवत्सरं दीर्घमायुः।